श्री राम जय राम श्री राम जय जय राम। नारायण समारंभां शंकराचार्य मध्यमां यशोदाचार्य पर्यन्तां वन्दे गुरु परंपरां। श्री गुरुचरण सरोज रज निज मन मुकुर सुधारि बरनौ रघुबर विमल जसु जो दायक फल चार। ओम श्री सीताराम चंद्राभ्यां नमः। ओम उमा महेश्वराभ्यां नमः। ओम श्री एकादशमुखी दक्षिणेश्वर धाम सरकार श्री नमः। श्रीमद्भगवद्गीता। ओम नमः परमात्मने। श्रीमद्भगवद्गीता। ओम श्री अशीतियोऽध्याय। अर्जुनवाच ध्यायसि चेत् कर्मणस्ते मता बुद्धिर्जनार्दन तत्किं कर्माणि घोरे मां नियोजयसि केशव। व्यामिश्रेणेव वाक्येन बुद्धिं मोहयसीव मे तदेकं वद निश्चित्य येन श्रेयो अहमाप्नुयाम्। श्री भगवान् उवाच लोके यस्मिन् द्विविधा निष्ठा पुरा प्रोक्ता मया नघ ज्ञानयोगेन सांख्यानां कर्मयोगेन योगिनां। न कर्मणामनारम्भात् नैष्कर्म्यं पुरुषोऽश्नुते न च सन्न्यस्यनादेवो सिद्धिं समधिगच्छति। न हि कश्चित् क्षणमपि जातुतिष्ठत्य कर्मकृत् कार्यते हवसः कर्मो सर्वः प्रकृतिजैर्गुणैः। कर्मेन्द्रियाणि संयम्य ययास्ते मनसा स्मरन् इन्द्रियार्थान् विमूढात्मा मिथ्याचारः स उच्यते। यस्त्विन्द्रियाणि मनसा नियम्यारभते अर्जुन कर्मेन्द्रियैः कर्मयोगामसक्तः स विशिष्यते। नीतं कुरु कर्म त्वं कर्मजायो ह्यकर्मणः शरीरयात्रापि च ते न प्रसिद्धेयेक कर्मणः। यज्ञार्था कर्मणोऽन्यत्र लोके अयं कर्म बन्धनः तदर्थं कर्म कौन्तेय मुक्तसंगः समाचर। सह यज्ञाः प्रजाशिष्टा वा पुरोवाच प्रजापतिः अनेन प्रसविष्य सेमेव यो अस्त्विष्ट कामधोक् देवान् भावयतानेन ते देवा भावयन्तु वः परस्परं भावयन्तः श्रेयः परमवाप्स्यथ। इष्टभोगान् हि वो देवा दास्यन्ते यज्ञभाविताः ते दैतान् प्रदायेभ्यो यो भुक्ते स्तेन एव सः। यज्ञशिष्टाशिना सन्तो मुच्यन्ते सर्वकिल्बिषैः भुञ्जते ते त्वधं पापा ये पचन्त्यात्मकारणात्। अन्नाद् भवन्ति भूतानि पर्जन्यादन्नसम्भवः। यज्ञाद् भवति पर्जन्यो यज्ञः कर्म समुद्भवः। कर्म ब्रह्मोद्भवं विद्धि ब्रह्माक्षर समुद्भवम्। तस्मात् सर्वगतं ब्रह्म नित्यं यज्ञे प्रतिष्ठितम्। एवं प्रवर्तितं चक्रं नानुवर्तेह वर्तयतीह यः अघायुरिन्द्रियारामो मोघं पार्थ स जीवति। यस्त्वात्मरतिरेवो स्यादात्मतृप्तस्वमस्य मानवः आत्मन्येव च सन्तुष्टस्तस्य कार्यं न विद्यते। नैव तस्य कृतेनार्थो नाकृतेनेह कश्चन न चास्य सर्वभूतेषु कश्चिदर्थव्यपाश्रयः। तस्मादसक्ता सत्तं कार्यं कर्म समाचर असक्तो ह्यचरन् कर्म परमाप्नोति पुरुषः। कर्मणैव हि संसिद्धिमास्थिता जनकादयः लोकसंग्रहमेवापि सम्पश्यन् कर्तुमर्हसि। यद्यदाचरति श्रेष्ठस्तत्तद्देवोत्तरो जनः स यत्प्रमाणं कुरुते लोकस्तदनुवर्तते। न मे पार्थादि कर्तव्यं त्रिषु लोकेषु किंचन नानवाप्तमवाप्तव्यं वर्त एव सच कर्मणि। यदि अहं न वर्तेयं जादु कर्मणि तन्द्रितः मन्वर्तमानुवर्तन्ते मनुष्याः पार्थ सर्वशः। उद्सीदेयुरिमे लोका न कुर्यान् कर्म चेदहं शङ्करस्य च कर्ता स्यामुपहन्यामिमाः प्रजाः। सक्ताः कर्मण्य विद्वांसो यथा कुर्वन्ति भारत कुर्याद्
विद्वांस तथासक्तश्चिकीर्षुर्लोकसंग्रहं न बुद्धिर्भेदं जनेद्यज्ञानां कर्मसंगिनां जीवयेत् सर्वकर्माणि विद्वान् युक्तः समाचरन् प्रकृतेः क्रियमाणानि गुणैः कर्माणि सर्वशः अहंकार विमूढ़ात्मा कर्ताहमिति मन्यते तत्त्ववित्तु महाबाहो गुणकर्म विभागयोः गुणागुणेषु वर्तन्तो इति मत्वा न सज्जते प्रकृतिर्गुणसम्मूढ़ा सज्जन्ते गुणकर्मसु तान् कृष्णविदो मन्दान् कृष्णविन्न विचालयेत् मयि सर्वाणि कर्माणि सन्न्यस्य अध्यात्मचेतसा निराशीर्निर्ममो भूत्वा युद्धस्व विगतज्वरः ये मे मतमिदं नित्यमनुतिष्ठन्ति मानवाः श्रद्धावन्तो अनुसूयन्तो मुच्यन्ते तेऽपि कर्मभिः यं त्वेतद्भ्यसूयन्तो नानुतिष्ठन्ति मे मतं सर्वज्ञानविमूढास्तान् विद्धि नष्टान् चेतसः सदिशं चेष्टते स्वस्याः प्रकृतिर्ज्ञानवानपि प्रकृतिं यान्ति भूतानि निग्रहा किं करिष्यति इन्द्रियस्येन्द्रियास्यार्थे रागद्वेषौ व्यवस्थितौ तयोर्न वशमागच्छेत् तौ ह्यास्य परिपन्थिनौ श्रेयान् धर्मो विगुणः परधर्मान् स्वनिष्ठितां स्वधर्मे निधनं श्रेयः परधर्मो भयावः अर्जुनवाच अदकेन प्रयुक्तो अयं पापं चरति पुरुषः अनवच्छिन्नपि वाष्णेये बलादिव नियोजितः श्री भगवानुवाच काम एषे क्रोधेशे रजो गुण समुद्भवः महासनो महापाप्मा विद्धेनामिहि वरिणं धूम्रेणाम्रियते बहिर्यथादर्शो मलेन च यथोल्बेनावृतो गर्भः तथा तेनेदमावृतम् आवृतं ज्ञानमेतेन ज्ञानिनो नित्यवर्णा कामरूपेण कौन्तेय धूसूरेण नलेन च इंद्रियाणि मनोबुद्धिस्रस्याधिष्ठानमुच्यते एतैर्विमोहयत्येव ज्ञानमावृत्य देहिनं तस्मात् त्वमिन्द्रियाण्यादौ नियम्य भरतर्षभ पाप्मानं प्रजहित्वेनं ज्ञानविज्ञाननाशनम् इंद्रियाणि पराण्याहुः इंद्रियेभ्यः परं मनः मनसस्तु परा बुद्धिर्यो बुद्धे परतस्तु सः एवं बुद्धे परं बुद्ध्वा संस्तभ्यात्मानमात्मना जय शत्रुं महाबाहो कामरूपं दुरासदम् ओम तत्सदिति श्रीमद्भगवद्गीता ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे कर्मयोगो नाम तृतीयोऽध्यायः। श्रीराम जय राम जय जय राम, श्रीराम जय राम।